వాసన చూసి వెనక వేసుకోండి. ప్రాణాయామం. ఓం చమ్య ధర్మపత్న్యాः అపర్ణా నామరయస్య అనయోర్దంపత్యోః శాన్వి ఆస్యా నామరయస్య ఆస్యా మూవీస్ నామరయస్య ఏతేషాం సహ కుటుంబానాం జైన్స్ నాని నామరయస్య नीचे नीचे गोत्र आपका नाम युक्ति नामधेयस्य एतेषां सह कुटुम्बानां सह बान्धवानां क्षेमस्थैर्यधैर्यवीर्य विजयाभयाैरारोग्यरासित्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विधबलपुरुषार्थसिद्ध्यर्थम् आध्यात्मिक आदिदैविकादिभौतिकतापत्रेणिनारार्थमनोभीष्टकामनासिद्ध्यर्थं राजद्वारे राजमुखे सर्वरादिग्विजयप्रसादासिद्ध्यर्थं मनोभीष्टकामनासिद्ध्यर्थं मनोभीष्टकामनासिद्ध्यर्थं राजद्वारे राजमुखे सर्वरादिग्विजयप्रसादासिद्ध्यर्थं यजमानस्य व्यापारसंस्थानां नामकायाः दिनदिनाभिवृद्ध्यर्थं महालक्ष्मी परिपूर्णता कृपाकटाक्षरासिद्ध्यर्थम् अप्राप्य लक्ष्मी प्राप्त्यर्थं प्राप्य लक्ष्मी स्थिरनिवासदासिद्ध्यर्थं मध्यदिवसे यजमानस्य नूतन सिनिमा इंडस्ट्री नामधेयस्याद्य सत्तद्देवता पूजाख्यङ्कर्म करिष्ये तदंगा कलश आराधनाख्यङ्कर्म करिष्ये तदंगा कलश आराधनाख्यङ्कर्म करिष्ये कलशं गन्धपुष्पाक्षतैरभ्यर्चयेत् ओम ओम कलिहस्य मुखे विष्णो खण्डे रुद्रासमाचिताः मूले तत्तथितो ब्रह्मा मध्ये मातुगणास्पताः उक्षो दोषाकरा सर्वे सप्तद्वीपावसुन्दरः ऋग्वेदोदय जुर्वेदः सामवेदो अधर्वणः अङ्गैष्टासहिता सर्वे कलिशाम्बुसमाचिताः ओम आ कलशे सदा पवित्रे परीशिच्यते मुक्ते रत्नेषु वर्तते ओम आपो वा इदकं सर्वं विश्वा भूतान्याव प्राणावापो नवाव सम्राडापो विराडाप स्वराडापो योगुष्याव सत्यमाप सर्वा देवता आपो भोर्भुवस्वरापो ओम गंगे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु पूजा द्रव्याणि देवता आत्मानं च सम्प्रोक्षयेत् अपवित्र पवित्रो वा सर्वाविस्ताङ्गनो स्मरेत् पुण्डरीकाक्षं सभाख्याभ्यन्तरश्रुतिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः तरङ्ग ॐ इमं वस्त्राणि विवसावजारेयोरुच्छिद्रा वन्दमो विसर्गाः अवादनुष्वा ऋतेन मित्रा वरुणा सचेते वरुणा सचेते तरंगा श्रीमन्महागणाधिपरिध्यान पूजाख्यङ्कर्म करिष्ये ओम गणानान्त्वा गणपतिं ववामहे कविं कवीनामुपश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्वन्वन्नोतिभिः सीरदादनम् ओम
नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानवशिष्यम् अवपश्चात्ता आदो पुरस्तात्ता आदो अवोत्तरात्ता आद अवदक्षिणात्ता आद अवचोर्ध्वात्ता आद अवाधरात्ता आद सर्वरोमां बाहि वाहि समन्ता त्वं वाङ्मयस्त्वं जिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा स्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणारीं पूर्वमुच्चार्य वर्णारीं निरन्तरं मनुस्वारप्रतरः अर्धे नृतं दारेणुद्धं येदत्तोमनुस्वरूपं गकारपोर्वरूपम् अकारो मध्यमरूपं मनुस्वारचान्यरूपं बिन्दुरुत्तररूपं नारसन्धानं संहिता सन्धिः सैचा गणेश विद्या गणकृषिः जगद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् श्रीमन्महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनार्थं पुष्पाणीं समर्पयामि आसनार्थं पुष्पाणीं समर्पयामि ॐ इमं मे वर्णश्रुतीव मद्या च मृडया त्वामवस्रातिके दत्त्वायामि वन्दमान सदा चास्तो यमानो अविर्भे अहेणमानो वर्णेन बोध्यं प्रमाण आयु प्रमोजि वर्णान्तर्यामिन् भगवन् पुण्डरीकाक्षाय नमः ॐ इमं मे वर्णश्रुतीव मद्या च मृडया त्वामवस्रातिके दत्त्वायामि वन्दमान सदा चास्ते यजमानो अविर्भे अहेणमानो वर्णेन बोध्यं प्रमाण आयु प्रमोजि वर्णान्तर्यामिने नमः भगवन् पुण्डरीकाक्षम् आवाहयामि स्थापयामि पूजयामि वर्णान्तर्यामि भगवन् पुण्डरीकाक्षम् आवाहयामि स्थापयामि पूजयामि वर्णान्तर्यामिन् भगवन् पुण्डरीकाक्षम् आवाहयामि स्थापयामि पूजयामि आवाहिता देवताभ्यो नमो नमः ॐ ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रस्ताग्निस्तराष्ट्रं धारयतां ध्रुवं ध्रुवं ध्रुवेण अभिषा तस्मै देवा अभिब्रवन् अयं च ब्रह्मणस्पतिः ध्रुवन्ते ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रस्ताग्निस्तराष्ट्रं धारयतां ध्रुवं ध्रुवं ध्रुवेण अभिषा तस्मै देवा अभिब्रवन् अयं च ब्रह्मणस्पतिः ॐ हृदयास्म हव्येन वसोमसद्य मित्रं देवं मित्रदेयन्नोऽस्तु अनुराधान् अभिषा वर्धयन्तः शतं देवेम शरदः सवीरा आयुष्येवेन्द्रिये प्रतिष्ठति